श्री गणेशाय नमः। श्री भैरव अष्टोत्तर शतनामस्तोत्रम्। ध्यानम्। वन्दे बालं स्फटिकसदृशं कुन्तलोद्भासिवक्त्रं दिव्याकल्पैर्नवमणिमयैः किङ्किणीनूपुराढ्यैः दीप्ताकारं विशदवदनं सुप्रसन्नं महेशं हस्ताब्जाभ्यां बटुकमनिशं शूलखड्गौ दधानं। विनियोगः। अस्य श्री बटुकभैरव नामाष्ट शतक आपदुद्धारण स्तोत्र मन्त्रस्य बृहदारण्यक ऋषिः श्री बटुकभैरवो देवता अनुष्टुप् छन्दः ह्रीं बीजं बटुकायेति शक्तिः प्रणवः कीलकम् अभीष्टसिद्ध्यर्थे पाठे जपे विनियोगः। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खर्परासीश्वरान्तकः रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कङ्कालः कालशमनः कलाकाष्ठातनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कङ्काली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभानवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिलोचनो ज्वलन्नेत्रस्त्रिशिखी च त्रिलोकपः त्रिनेत्रतनयोडिम्बः शान्तः शान्तजनप्रियः बटुको बहुवेशश्च खड्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः सौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः सिद्धः शङ्करप्रियबान्धवः अष्टमूर्तिनिधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखी सखा भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कङ्कालधारी मुण्डी च नागयज्ञोपवीतकः जृम्भणो मोहनस्तम्भी मारणः क्षोभणस्तथा शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः बलिभुग् बलिभुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टभूतनिसेवितः कामी कलानिधिकान्तः कामिनी वस्कृतवशी सर्वसिद्धिप्रदो वैद्यः प्रभुर्विष्णुरितीव हि अष्टोत्तरशतं नाम्नां भैरवस्य महात्मनः मया ते कथितं देवी रहस्यं सार्वकामिकं य इदं पठते स्तोत्रं नामाष्टशतमुत्तमं न तस्य दुरितं किञ्चिन् न च भूतभयं तथा न न च मारीभयं तस्य ग्रहराजभयं तथा। न शत्रुभ्यो भयं किञ्चित् प्राप्नुयान्मानवः क्वचित्। पातकानां भयं नैव यः पठेत् स्तोत्रमुत्तमम्। मारीभये राजभये तथा चौराग्निजे भये औत्पातिकभये चैव तथा दुःस्वप्नजे भये बन्धने च तथा घोरे पठेत् स्तोत्रमनुत्तमम्। सर्वं प्रशममायाति भयं भैरवकीर्तनात्। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् शमशानवासी मांसासी खर्परासीश्वरान्तकः रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कङ्कालः कालशमनः कलाकाष्ठातनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कङ्काली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभानवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिलोचनो ज्वलन्नेत्रस्त्रिशिखी च त्रिलोकपः त्रिनेत्रतनयो डिम्बः शान्तः शान्तजनप्रियः बटुको बहुवेशश्च खड्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः सिद्धः शङ्करप्रियबान्धवः अष्टमूर्तिनिधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखी सखा भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कङ्कालधारी मुण्डी च नागयज्ञोपवीतकः जृम्भणो मोहनस्तम्भी मारणः क्षोभणस्तथा शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः बलिभुग् बलिभुङ्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टभूतनिसेवितः कामी कलानिधि कान्तः कामिनी वस्कृतवशी सर्वसिद्धिप्रदो वैद्यः प्रभुर्विष्णुरितीव हि अष्टोत्तरशतं नाम्नां भैरवस्य महात्मनः मया ते कथितं देवि रहस्यं सार्वकामिकं य इदं पठते स्तोत्रं नामाष्टशतमुत्तमं न तस्य दुरितं किञ्चिन् न च भूतभयं तथा न च मारीभयं तस्य ग्रहराजभयं तथा न शत्रुभ्यो भयं किञ्चित् प्राप्नुयान्मानवः क्वचित् पातकानां भयं नैव यः पठेत् स्तोत्रमुत्तमम्। मारीभये राजभये तथा चौराग्निजे भये औत्पातिकभये चैव तथा दुःस्वप्नजे भये बन्धने च तथा घोरे पठेत् स्तोत्रमनुत्तमम्। सर्वं प्रशममायाति भयं भैरवकीर्तनात्। ॐ। भैरवो भूतनाथश्च भूतात्मा भूतभावनः। क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट्। शमशानवासी मांसासी खर्परासीश्वरान्तकः। रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः। कङ्कालः कालशमनः कलाकाष्ठातनुः कविः। त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः। शूलपाणिः खड्गपाणिः कङ्काली धूम्रलोचनः। अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः। धनदो धनहारी च धनवान् प्रतिभानवान्। नागहारो नागकेशो व्योमकेशः कपालभृत्। कालः कपालमाली च कमनीयः कलानिधिः। त्रिलोचनो ज्वलन्नेत्रस्त्रिशिखी च त्रिलोकपः। त्रिनेत्रतनयो डिम्बः शान्तः शान्तजनप्रियः। बटुको बहुवेशश्च खड्वाङ्गवरधारकः। भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः। धूर्तो दिगम्बरः सौरिर्हरिणः पाण्डुलोचनः। प्रशान्तः शान्तिदः सिद्धः शङ्करप्रियबान्धवः। अष्टमूर्तिनिधीशश्च ज्ञानचक्षुस्तपोमयः। अष्टाधारः षडाधारः सर्पयुक्तः शिखी सखा। भूधरो भूधराधीशो भूपतिर्भूधरात्मजः। कङ्कालधारी मुण्डी च नागयज्ञोपवीतकः। जृम्भणो मोहनस्तम्भी मारणः क्षोभणस्तथा। शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः। बलिभुग् बलिभुङ्नाथो बालो बालपराक्रमः। सर्वापत्तारणो दुर्गो दुष्टभूतनिसेवितः। कामी कलानिधि कान्तः कामिनी वस्कृतवशी। सर्वसिद्धिप्रदो वैद्यः प्रभुर्विष्णुरितीव हि। अष्टोत्तरशतं नाम्नां भैरवस्य महात्मनः। मया ते कथितं देवि रहस्यं सार्वकामिकं। य इदं पठते स्तोत्रं नामाष्टशतमुत्तमं। न तस्य दुरितं किञ्चिन् न च भूतभयं तथा। न च मारीभयं तस्य गृहराजभयं तथा। न शत्रुभ्यो भयं किञ्चित् प्राप्नुयान्मानवः क्वचित्। पातकानां भयं नैव यः पठेत् स्तोत्रमुत्तमम्। मारीभये राजभये तथा चौराग्निजे भये। औत्पातिकभये चैव तथा दुःस्वप्नजे भये। बन्धने च तथा घोरे पठेत् स्तोत्रमनुत्तमम्। सर्वं प्रशममायाति भयं भैरवकीर्तनात्। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः। क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट्। शमशानवासी मांसासी खर्परासीश्वरान्तकः। रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः। कङ्कालः कालशमनः कलाकाष्ठातनुः कविः। त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः। शूलपाणिः खड्गपाणिः कङ्काली धूम्रलोचनः। अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः। धनदो धनहारी च धनवान् प्रतिभानवान्। नागहारो नागकेशो व्योमकेशः कपालभृत्। कालः कपालमाली च कमनीयः कलानिधिः। त्रिलोचनो ज्वलन्नेत्रस्त्रिशिखी च त्रिलोकपः। त्रिनेत्रतनयो डिम्बः शान्तः शान्तजनप्रियः। बटुको बहुवेशश्च खड्वाङ्गवरधारकः। भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः। धूर्तो दिगम्बरः सौरिर्हरिणः पाण्डुलोचनः। प्रशान्तः शान्तिदः सिद्धः शङ्करप्रियबान्धवः। अष्टमूर्तिनिधीशश्च ज्ञानचक्षुस्तपोमयः। अष्टाधारः षडाधारः सर्पयुक्तः शिखी सखा। भूधरो भूधराधीशो भूपतिर्भूधरात्मजः। कङ्कालधारी मुण्डी च नागयज्ञोपवीतकः। जृम्भणो मोहनस्तम्भी मारणः क्षोभणस्तथा। शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः। बलिभुग् बलिभुङ्नाथो बालो बालपराक्रमः। सर्वापत्तारणो दुर्गो दुष्टभूतनिसेवितः। कामी कलानिधि कान्तः कामिनी वस्कृतवशी। सर्वसिद्धिप्रदो वैद्यः प्रभुर्विष्णुरितीव हि। अष्टोत्तरशतं नाम्नां भैरवस्य महात्मनः। मया ते कथितं देवि रहस्यं सार्वकामिकं। य इदं पठते स्तोत्रं नामाष्टशतमुत्तमं। न तस्य दुरितं किञ्चिन् न च भूतभयं तथा। न च मारीभयं तस्य गृहराजभयं तथा। न शत्रुभ्यो भयं किञ्चित् प्राप्नुयान्मानवः क्वचित्। पातकानां भयं नैव यः पठेत् स्तोत्रमुत्तमम्। मारीभये राजभये तथा चौराग्निजे भये। औत्पातिकभये चैव तथा दुःस्वप्नजे भये। बन्धने च तथा घोरे पठेत् स्तोत्रमनुत्तमम्। सर्वं प्रशममायाति भयं भैरवकीर्तनात्। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः। क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट्। शमशानवासी मांसासी खर्परासीश्वरान्तकः। रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः। कङ्कालः कालशमनः कलाकाष्ठातनुः कविः। त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः। शूलपाणिः खड्गपाणिः कङ्काली धूम्रलोचनः। अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः। धनदो धनहारी च धनवान् प्रतिभानवान्। नागहारो नागकेशो व्योमकेशः कपालभृत्। कालः कपालमाली च कमनीयः कलानिधिः। त्रिलोचनो ज्वलन्नेत्रस्त्रिशिखी च त्रिलोकपः। त्रिनेत्रतनयो डिम्बः शान्तः शान्तजनप्रियः। बटुको बहुवेशश्च खड्वाङ्गवरधारकः। भूताध्यक्षः पशुपतिर्भिक्षुकः। भिक्षुकः परिचारकः। धूर्तो दिगम्बरः सौरिर्हरिणः पाण्डुलोचनः। प्रशान्तः शान्तिदा सिद्धः शङ्करप्रियबान्धवः। अष्टमूर्तिनिधिशश्च ज्ञानचक्षुस्तपोमयः। अष्टाधारः षडाधारः सर्पयुक्तः शिखी सखा। भूधरो भूधराधीशो भूपतिर्भूधरात्मजः। कङ्कालधारी मुण्डी च नागयज्ञोपवीतकः। जृम्भणो मोहनस्तम्भी मारणः क्षोभणस्तथा। शुद्धो नीलाञ्जनप्रख्यो दैत्यः मुण्डभूषितः। बलिभुग् बलिभुङ्नाथो बालो बालपराक्रमः। सर्वापत्तारणो दुर्गो दुष्टभूतनिसेवितः। कामी कलानिधि कान्तः कामिनी वस्कृतवशी। सर्वसिद्धिप्रदो वैद्यः प्रभुर्विष्णुरितीव हि। अष्टोत्तरशतं नाम्नां भैरवस्य महात्मनः। मया ते कथितं देवि रहस्यं सार्वकामिकं। य इदं पठते स्तोत्रं नामाष्टशतमुत्तमं। न तस्य दुरितं किञ्चिन् न च भूतभयं तथा। न च मारीभयं तस्य गृहराजभयं तथा। न शत्रुभ्यो भयं किञ्चित् प्राप्नुयान्मानवः क्वचित्। पातकानां भयं नैव यः पठेत् स्तोत्रमुत्तमम्। मारीभये राजभये तथा चौराग्निजे भये। औत्पातिकभये चैव तथा दुःस्वप्नजे भये। बन्धने च तथा घोरे पठेत् स्तोत्रमनुत्तमम्। सर्वं प्रशममायाति भयं भैरवकीर्तनात्।